एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमा मय्यावेश्य मनो ये मां नित्ययुक्त उपासते श्रद्धया परयो वेदा ते मे युक्ततमा मदा ये त्वक्षरमनर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र अचिन्त्यं च कूटस्थमचलं ध्रुवं संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रता क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहुवद्भिरुवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराम् अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धृता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेश्य चेतसां मय्येव मनयादल्सौ मयि बुद्धिं निवेशय निवशिष्यस्य मय्येव अतयूर्थं न संशया अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो चाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमधिकर्माणि कुर्वन् सिद्धिमवाप्स्यसि।